वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरस्थ पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य दाधाग् वधाप् इति सूत्रस्य तृतीयः अंशः मया अध्याप्यते। अस्मिन् पाठ्यांशे एते विषयाः भवन्ति। दीङ्गः प्रतिषेधः स्थाग्भो ऋत्वे उपादास्त इत्यत्र घुसंज्ञा प्राप्नोति, तत्र प्रतिषेधार्थम् इदं वार्तिकमिति आशयः। रूपग्रहणात् अयं दोषः, प्रकृतिग्रहणे उपदिदीशते इत्यत्र दोषापादनं तद्वारणञ्च, रूपग्रहणेपि उपादास्ता इत्यत्र सन्निपातपरिभाषया घुसंज्ञा वारणं। दाप् प्रतिषेधे न दैप्यनेजन्तत्वात् इति वार्तिकं। सिद्धमनुबन्धस्य अनेकान्तत्वात् पित् प्रतिषेधाद्वा इति वार्तिकद्वयं। यथान्यासमेव अस्तु इति समाधानं। नानुबन्धकृतमनेजन्तत्वम् अथवा दावेवायं न दैप् इति च। इदानीम् अस्य पाठ्यस्य उपोद्घातः मया उच्यते। अस्य पाठ्यस्य इदं वार्तिकं प्रवृत्तं वर्तते। दीङ्गः प्रतिषेधः स्थाग्भो ऋत्वे इति। उपादास्ता इत्यत्र घुसंज्ञा प्राप्नोति, अतः दीङ्गः प्रतिषेधः वक्तव्यः इति। दीङ् क्षये इत्यस्मात् धातोः लुङि प्रथमपुरुषैकवचने तप्रत्यये च्लि प्रत्यये सिजादेशे अडागमे उप आ दा सु त नैवम् उप आ दी सु त इत्यवस्थायां मीनाति मिनोति दीङ्गान् ल्यपि च इति सूत्रेण आत्वे सवर्णदीर्घे उपादासुत इत्यवस्थायाम् इदानीं दारूपत्वं वर्तते, अर्धवत्वं च वर्तते। अतः दाधाग्वदाप् इति सूत्रेण दा रूपस्य घुसंज्ञा प्राप्नोति। घुसंज्ञायां को दोषः इत्युक्तौ स्थाग्भोरिच्चा इति सूत्रेण घुसंज्ञकस्य अस्य दा इत्यस्य आकारस्य इकारः प्राप्नोति, सिचः कित्वं च प्राप्नोति। स्थाग्भोरिच्चा इति सूत्रस्य अयमेव अर्थः। स्थाग्भोः इकारः सिचः कित्वं च इति। इदमत्र पृच्छ्यते, रूपग्रहणाद्वा अयं दोषः प्रसक्तः उत प्रकृतिग्रहणाद्वा अयं दोषः प्रसक्तः इति। दाधारूपाणां घुसंज्ञा इति रूपग्रहणादेव अयं दोषः प्रसक्तः। प्रकृतिग्रहणात् अयं दोषः न प्रसक्तः। प्रकृतिग्रहणे उपदिदीशते इत्यत्र दोषः भवति। उपा इत्युपसर्गपूर्वकात् दीङ् क्षये इत्यस्मात् धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रेण सनि धातोः द्वित्वे अभ्यासहरस्वे उपदिदीसा इति जाते षत्वे उपदिदीशते इति रूपं भवति। अत्र
यदि दी इत्यस्य दा प्रकृतित्वात् घुसंज्ञा स्यात् तर्हि सनि मीमा घु रभ लभ शक पत पदा मच इस् इति सूत्रेण दी इत्यस्य यदि घुसंज्ञा स्यात् तर्हि ईकारस्य इसादेशः दिस्सा उपा दिस्सा इति जाते धातोः द्वित्वे अत्र लोपोऽभ्यासस्य इति सूत्रेण अभ्यासलोपे उपा दिस्सा इति जाते सकारस्य तकारादेशे उपदित्सते इति रूपम् अनिष्टं रूपं प्राप्नोति। अतः प्रकृतिग्रहणात् अयं दोषः, परन्तु भाष्ये नैष दोषः न चेयं दा प्रकृतिः इति समाधानम् उक्तम्। अयं दी दा प्रकृतिः नैव भवितुम् अर्हति। आकारान्तानाम् एजन्ताः प्रकृतयः, एजन्तानां च ईकारान्ताः प्रकृतयः। अत्र दी इति दे इत्यस्य प्रकृतिः भवतु, परन्तु दा इत्यस्य प्रकृतिः नैव भवति। न च प्रकृतिः प्रकृतिग्रहणेन गृह्यते इति तत्र समाधानम् उक्तम्। अतः प्रकृतिग्रहणे अयं दोषः आपादयितुं नैव शक्यते। रूपग्रहणे उपादास्ता इत्यत्र दोषः उक्तः किल, सोऽपि दोषः नास्ति। देङः प्रतिषेधः नैव वक्तव्यः। कथं स्थाग्भोरिच्चा इति त्वं वार्यते इत्युक्तौ सन्निपातपरिभाषया तत्र घुसंज्ञावारणं भवति इति प्रतिपादितं वर्तते। सन्निपातलक्षणो विधिः अनिमित्तं तद्विघातस्य इति अयं विषयः तदंशविवरणे मया प्रतिपाद्यते। अनन्तरं दा प्रतिषेधे न दैप्यनेजन्तत्वात् इति वार्तिकं प्रवृत्तं वर्तते। यदि अदाप् इति दापः प्रतिषेधः उच्यते, सः प्रतिषेधः दैपि न प्रवर्तते। कुतः? धातोः अनेजन्तत्वात्, तत्र दाप्रूपत्वस्य अभावात्। तत्र समाधानद्वयमुक्तं वार्तिककारैः। सिद्धमनुबन्धस्य अनेकान्तत्वात् इति एकं समाधानम्, अनुबन्धाः इत्संज्ञकवर्णाः अनवयवाः इति। पित् प्रतिषेधाद्वा इति अपरं समाधानं। दाधा घ्वपित् इति सूत्रं क्रियते इति। अनन्तरं यथान्यासमेवास्तु इति पुनः प्रतिपादितम्। यथान्यासे अनुबन्धानाम् अनेकान्तत्वात् न दोषः। यदि अनुबन्धाः एकान्ताः स्युः तर्हि कथमिति आशंका कृता, सा च आशंका समाहिता। नानुबन्धकृतम् अनेजन्तत्वम् इति तत्र एका परिभाषा प्रवृत्ता वर्तते। दापः यः घुसंज्ञा प्रतिषेधः सः दैपि कथं सिद्धः भवति? कुतः इत्युक्तौ यदि अनुबन्धाः एकान्ताः स्युः तर्हि दैप् धातोः पकारस्य अवयवत्वात् पकारसद्भावे आत्वा अप्रवृत्तेः दाप्रूपत्वस्य अभावात् कथं घुसंज्ञा प्रतिषेधः इति प्रश्नः कृतः। नानुबन्धकृतम् अनेजन्तत्वम् इति समाधानमुक्तम्। अनुबन्धकृतम् अनेजन्तत्वं नास्ति, किन्तु एजन्तत्वमेव। अतः पकारसद्भावेपि आत्वम् अवश्यं प्रवर्तते, दाप्रूपत्वं वर्तते इति कृत्वा घुसंज्ञा प्रतिषेधः सिद्ध्यति इति। अथवा दैप् शोधने इति धातुरपि दाप् शोधने इति दिवादौ पठ्यते, अतोपि न दोषः इत्यपि अस्मिन् पाठ्यांशे प्रतिपादितं वर्तते। इदानीं देङः प्रतिषेधः स्थाघ्वोरित्वे इति वार्तिकं प्रवृत्तं वर्तते। तस्य अर्थः मया विव्रियते। स्थाघ्वोरित्वे कर्तव्ये देङः घुसंज्ञा प्रतिषेधः वक्तव्यः इति वार्तिकस्य अर्थः। उपादास्तास्य स्वरः शिक्षकस्य इत्यस्मिन् प्रयोगे
उपादास्ता इति प्रयोगः। उप इत्युपसर्गपूर्वकात् दीङ् क्षये इत्यस्मात् धातोः लुङि प्रथमपुरुषैकवचने आत्मनेपद तप्रत्यये चिलिलुङि इति सूत्रेण चिलि प्रत्यये चिलेस्सि इति सूत्रेण सिजादेशे अडागमे उपादीसुता इति जाते इदानीं मीनाति मिनोति दीङ्गान् ल्यपि च इति सूत्रेण आकारे नाम ईकारस्य आकारे उपादास्ता इति जाते उपादास्ता इति रूपं भवति। इदानीम् अत्र दारूपस्य सम्भवात् दाधाघ्वदापि सूत्रेण अस्य दा इत्यस्य घुसौज्ञा प्राप्नोति। घुसौज्ञायां को दोषः इत्युक्तौ स्थाघ्वोरिच्चा इति सूत्रेण आकारस्य दा इत्यस्य यः आकारः तस्य यत्वं सिचः केत्वं च प्राप्नोति। स्थाघ्वोरिच्चा इति सूत्रस्य अयमर्थः एतयोः इकारः आदेशः स्यात् सिच्च कित् स्यात् तङि इति। यदि इत्वं भवेत् तर्हि उपादिस्ता इति जाते ह्रस्वादङ्गाति सूत्रेण सिचः लोपे उपादित इति अनिष्टं रूपं प्रसज्यते। अतः उपादास्ता इत्यत्र दीङ् धातोः निष्पन्नः यः दा इति शब्दः तस्य घुसौज्ञा प्रतिषेधः वक्तव्यः इति। अत्र इदं पृष्टं महाभाष्ये कुतः पुनः अयं दोषः प्रसज्यते, किं प्रकृतिग्रहणात् प्रसज्यते उत रूपग्रहणात् इति। महाभाष्ये इदमुक्तं रूपग्रहणात् इदं प्रसज्यते इति। दाधाघ्वदापिति सूत्रस्य अयमर्थः उक्तः दाधारूपाणां घुसौज्ञा एवं दाधा प्रकृतीनामपि घुसौज्ञा इति। अत्र दाधारूपत्वात् उपादास्ता इत्यत्र दा इत्यस्य दारूपत्वात् घुसौज्ञा प्राप्ता रूपग्रहणात् प्राप्ता तस्याः घुसौज्ञायाः प्रतिषेधः वक्तव्यः इति अस्य वार्तिकस्य अर्थः सम्पन्नः। उपादास्ता इत्यत्र रूपग्रहणाद्वा अयं दोषः उत प्रकृतिग्रहणाद्वा अयं दोषः इति पृष्टं किल, तत्र रूपग्रहणादेव दोषः इत्युक्तम्। प्रकृतिग्रहणे को दोषः इति इदानीं प्रतिपाद्यते। उपदिदीशते इत्यत्र दोषः इति। उपदातुम् इच्छति इत्यर्थे उपेत्युपसर्गपूर्वकात् दीङ् क्षये इत्यस्मात् धातोः कर्मणः समानकर्तृकादिच्छायां वा इति सूत्रेण सन् प्रत्यये धातोः द्वित्वे अभ्यासस्य ह्रस्वे सनः सकार षत्वे सन्नन्तात् लटि तङि शपि अतो गुणे इति पररूपे उपदिदीशते इति रूपं भवति। इदानीम् अयं दोषः इदानीं विव्रियते मया। दी इत्यस्मात् सन् प्रत्यये दी सा इत्यवस्थायाम् अस्य दी इत्यस्य दा प्रकृतित्वात् घुसौज्ञा प्राप्नोति। कथम्? तत्र मीनाति मिनोति दीङ्गान् ल्यपि च इति सूत्रेण मीनाति मिनोति दीङ्गां ल्यपि परे आत्वं विहितं चकारात् अशिति एज् निमित्ते आत्वं विहितम्। एवञ्च मी इत्यस्य अशिति एज् निमित्ते आत्मविधानात् अत्र दी इत्यस्य दा प्रकृतित्व संभवात् कुतः घुसौज्ञा न भवति इति प्रश्नः वर्तते प्रकृतिग्रहणे।
इदमेकं मया वक्तव्यं भवति उपदिदीशते इति प्रक्रिया प्रदर्शनावसरे इको झल् इति सूत्रेण सनः कित्वात् दीगत ईकारस्य सार्वधातुकार्धातुकयोः इति गुणः न भवति इति भवद्भिः अवश्यं चिन्तनीयम्। एवञ्च उपदिदीशते इत्यत्र उप दी सा इत्यवस्थायां दा प्रकृतित्वात् दी इत्यस्य यदि घुसंज्ञा स्यात् तर्हि सनि मीमा घु रभलभ शकपत पदामचैस् इति सूत्रेण ईकारस्य इसादेशापत्तिः उप दिस् स संयोगो इति द्वित्वे दिस् दिस् स अत्र लोपोऽभ्यासस्य इति अभ्यासलोपे उप दिस् स सस्यार्धधातुके इति सूत्रेण सकारस्य तकारादेशे उपदित्सते इति अनिष्टं रूपं प्रसज्यते। अतः प्रकृतिग्रहणे अयं दोषः इति आशङ्क्य समाधानमपि भाष्ये उक्तं न चैष दोषः इति। न चेयं दा प्रकृतिः आकारान्तानाम् एजन्ताः प्रकृतयः एजन्तानाम् ईकारान्ताः प्रकृतयः। भोः दाधाघ्वतापिति सूत्रे प्रकृतिग्रहणम् अस्तु दाधारूपाणां प्रकृतयः के भवन्ति एजन्ताः भवन्ति एजन्तानां के प्रकृतिभूताः भवन्ति ईकारान्ताः भवन्ति न हि प्रकृतिः भवति। अत्र दी सा इत्यवस्थायां यः ईकारान्तः दी इति वर्तते सः दा प्रकृतिः नैव भवितुम् अर्हति। एवञ्च प्रकृतिग्रहणे क्रियमाणेपि उपदिदीशते इत्यत्र न दोषः न घुसंज्ञापत्तिः न सनिमीमा इति इसादेशापत्तिः इति भाष्ये उक्तम्। दीङ्गः प्रतिषेधः स्थाघ्वोरित्वे इति वार्तिकम् उक्तं किल रूपग्रहणात् उपादास्ता इत्यत्र दारूपत्वात् अस्यापि दारूपस्य दाधाघ्वतापिति सूत्रेण घुसंज्ञापत्तिः इत्युक्तं किल। वस्तुतः अयं दोषः नास्ति इति इदानीं प्रतिपाद्यते। घुसंज्ञायां किं भवति इति तदानीमेव मया प्रतिपादितं स्थाघ्वोरिच्च इति आकारस्य इकारः सिचः कित्वञ्च प्राप्नोति इति। एवञ्च तत्र घुसंज्ञावारणार्थं दीङ्गः प्रतिषेधः स्थाघ्वोरित्वे इति वार्तिकम् आरब्धं। वस्तुतः तदपि वार्तिकं नावश्यकमिति इदानीं प्रतिपाद्यते। तर्हि उपादास्ता इत्यत्र कथं घुसंज्ञाप्रतिषेधः सिद्ध्यति इत्युक्तौ सन्निपातपरिभाषया वारणं भविष्यति। सन्निपातलक्षणो विधिः अनिमित्तं तद्विघातस्य इति परिभाषा। सन्निपातः द्वयोः सम्बन्धः। सः निमित्तं यस्य सः सन्निपातलक्षणः विधिः इत्यस्य कार्यमित्यर्थः। तं विहन्ति इति तद्विघातः तस्य तद्विघातस्य तत्पदेन सन्निपातस्य ग्रहणम्। एवञ्च ययोः सम्बन्धं निमित्तीकृत्य जातः विधिः तस्य सन्निपातस्य विघाते निमित्तं न भवति इति परिभाषायाः अर्थः। मया एकम् उदाहरणं दीयते। शतानि सहस्राणि इति। शतशब्दात् जसि जससोसिः इति शीयादेशे शता इति स्थिते नपुंसकस्य झलसः इति सूत्रेण नुमागमे शतन् इति जाते। इदानीं श्नान्ता षट् इति सूत्रेण शतन् इत्यस्य षट्संज्ञायां षड्भ्यो लुक् इति सूत्रेण जसः लुक् प्राप्नोति। परन्तु सन्निपातपरिभाषया वारणं भवति। कथं? जसं निमित्तीकृत्य अथवा जसः षिम् आदेशं निमित्तीकृत्य जातः नुमागमः
षट्संज्ञा संपादन द्वारा जसः लुकः निमित्तं न भवति इति। एवमेव उपादास्ता इत्यत्रापि सन्निपातपरिभाषया वारणं भविष्यति। कथम्? उपा दी सु इत्यवस्थायां मीनाति मिनोति दीङ्गान् ल्यपि च इति सूत्रेण अशिति एज् निमित्ते ईकारस्य आकारः विहितः। सिच् प्रत्ययः अशित् प्रत्ययः एज् निमित्तश्च। यतः तस्मिन् परे ईकारस्य गुणसम्भवात्, तस्य सिचः अकित्वात्। एवञ्च अकित्वं निमित्तीकृत्य जातः आकारः उपादास्ता इति अवस्थायां स्थाघ्वोरिच्चा इति इकारस्य वा सिचः कित्वस्य वा निमित्तं न भवति। अनेन सूत्रेण आकारस्य इकारः सिचः कित्वञ्च विधीयते किल। अकित्वसन्निपातेन जातः आकारः अकित्वविघातकस्य कित्वस्य निमित्तं न भवति। एवञ्च स्थाघ्वोरिच्चा इति सूत्रं न प्रवर्तते। उपादास्ता इत्यत्र न कोऽपि दोषः। अतः दीङ्गः प्रतिषेधः स्थाघ्वोरित्वे इति वार्तिकं नारब्धव्यम्। इदानीं महाभाष्ये दा प्रतिषेधे न दैप्यनेजन्तत्वात् इति वार्तिकं प्रवृत्तं वर्तते। दाधाघ्वदापिति सूत्रेण दारूपाः धारूपाश्च घुसंज्ञाः स्युः दाब्दैपोर्विना इति उक्तं किल। अदापिति दापः प्रतिषेधः सिद्ध्यति, परन्तु दैप् धातोः अयं प्रतिषेधः न प्राप्नोति। कुतः? दाप्रूपत्वाभावात्। एवञ्च अवदातं मुखमित्यत्र अच उपसर्गात्तः इति सूत्रेण दा धातोः दकारस्य तकारादेशापत्तिः। अजन्तात् उपसर्गात् परस्य घोः तादेशः स्यात् इति अर्थः। आदेः परस्य इति सूत्रेण प्रथमवर्णस्य भवति, प्रत्यः इति रूपं भवति। प्र दा ता इति स्थिते प्रा इति अजन्त उपसर्ग सद्भावात् तस्मात् परस्य घोः दा इत्यस्य दकारस्य तकारादेशे प्रत्यः इति रूपं भवति। तत्र प्रा इत्युपसर्गपूर्वकात् दा धातोः क्तप्रत्ययः इति भवद्भिः भावनीयम्। एवमेव अवदातं मुखमित्यत्र दैप् धातोः पकारस्य संज्ञायां तत्रापि निष्ठाप्रत्यये आदेच उपदेशेषिति इति सूत्रेण आत्वे अवदातम् इति रूपं भवति। अत्र दाप्रूपत्वं नास्ति इति कृत्वा अदापिति निषेधः न प्राप्नोति, किन्तु दाधाघ्वदापिति सूत्रेण घुसंज्ञायाम् अचोपसर्गात्तः इति सूत्रेण दकारस्य तकारादेशः प्राप्नोति। अयि भोः दैपि आदेच उपदेशेषिति इति आत्वं क्रियताम्। आत्वानन्तरं दाप्रूपत्वम् अस्ति किल, अदापिति प्रतिषेधः प्रवर्तते किल। कथं घुसंज्ञायाः प्राप्तिः इति भवद्भिः प्रष्टुं नैव शक्यते। कुतः? दैप् धातुः न एजन्त धातुः, पकारान्त धातुः। अतः अनेजन्तत्वात् अत्र आदेश उपदेशेषिति सूत्रेण आत्मन्न प्रवर्तते, दाप्रूपत्वं नास्ति। यदि पकारलोपानन्तरं दै इति जाते तदानीं यदि आत्मं क्रियते तदा दारूपत्वम् अस्ति, दाप्रूपत्वं नास्ति किल। अतः दैपि अयं निषेधः न प्रवर्तते इति अयं दोषः वर्तते। अवदातं मुखमित्यत्र दारूपस्य घुसंज्ञा वारणाय इदं वार्तिकं प्रवृत्तं सिद्धमनुबन्धस्य अनेकान्तत्वात् इति। सिद्धं नाम अवदातं मुखमिति रूपं सिद्धं। कुतः? कथम्?
अनुबन्धस्य अनेकान्तत्वात् अनेकान्ता अनुबन्धाः इति। एकान्तः इत्यस्य अवयवः इत्यर्थः, अनेकान्तः इत्यस्य अनवयवाः इत्यर्थः। एते अनुबन्धाः इत्संज्ञकवर्णाः अनवयवाः इति इदानीं पक्षः स्वीक्रियते। कथम् अयं पक्षः सिद्ध्यति इत्युक्तौ यो हि अवयवः सः कदाचित् तत्र उपलभ्यते, अयं तु न तथा। तदर्थभूते विधेये कदाप्यदर्शनात्, नाम कुम्भकारः इत्यादि प्रयोगे अणः अकारे कदापि णकारः न दृश्यते। अतः एवं सिद्धं भवति अनेकान्ताः अनुबन्धाः इति। एवञ्च प्रकृते दैप् शोधने इत्यस्मात् धातोः निष्ठा तप्रत्यये पकारस्य अनवयवत्वात् पकारसद्भावेपि धातोः एजन्तत्वात् आदेश उपदेशेषिति इति सूत्रेण पकारसत्वे एव आत्वे दैप् किं भवति? दाप् भवति। एवञ्च दाप्रूपत्वात् अदापिति घुसंज्ञा प्रतिषेधः अत्रापि प्रवर्तते। अवदातं मुखम् इत्यत्र दा इत्यस्य घुसंज्ञायाः प्राप्तिः नास्ति। एवम् अचोपसर्गात्तः इति सूत्रेण दकारस्य तकारादेशस्य प्राप्तिरपि नास्ति। अवदातं मुखमित्यत्र घुसंज्ञावारणाय इदानीं परिहारान्तरम् उच्यते पित् प्रतिषेधाद्वा इति। पितः नाम पित्संज्ञकस्य घुसंज्ञा प्रतिषेधः उच्यते। नाम दाधाघ्वदाप् इति सूत्रे अदाप् इति पदस्थाने अपित् इति पदं योज्यते। दाधाघ्वपित् इति न्यासः क्रियते। नाम पित्संज्ञकस्य घुसंज्ञा न भवति इत्यर्थः। अदाप् इति नास्ति। इदानीं दाप् धातोः दैप् धातोश्च पकारस्य इत्संज्ञालोपयोः कृतयोः पित्वं भवति अनयोः धात्वोः। अतः दाधाघ्वपित् इति न्यासेन अत्र घुसंज्ञा प्रतिषेधः सिद्ध्यति इति सिद्धं भवति। अवश्यं दाधाघ्वदाप् इति सूत्रस्थाने दाधाघ्वपित् इति न्यासः अवश्यं कर्तव्यः। अन्यथा प्रणिदापयति इत्यत्रापि प्राणी इत्युपसर्गद्वयपूर्वकात् दाधातोः णिचि पुगागमे तत्र दाब्रूपस्य सत्वात् दापः सत्वात् तत्रापि अदाप् इति घुसंज्ञा प्रतिषेधः प्राप्नोति। घुसंज्ञा प्रतिषेधे नेर्गदनद इत्यादि सूत्रेण नेह नकारस्य नत्वञ्च न प्राप्नोति। यदि दाधाघ्वपित् इति न्यासः क्रियते तर्हि अस्य धातोः पित्वन्नास्ति इति कृत्वा निषेधः न प्रवर्तते। घुसंज्ञा सिद्ध्यति, न कोऽपि दोषः। अथवा तत्र दाधाघ्वदाप् इति स्थाने दाधाघ्वदाब् इति पठ्यते। अदाप् इति पदस्थाने अदाब् इति पठ्यते। दाप् दैपौ बान्तौ पठ्येते धातुपाठे। दाब् धातुः दैब् धातुः। प्रणिदापयति इत्यत्र दाब् रूपत्वं इति कृत्वा न घुसंज्ञा प्रतिषेधस्य प्राप्तिः। एवञ्च मुख्यं समाधानम् इदमागतम्। अदाप् इति पदस्थाने अपित् इति योजयित्वा दाधाघ्वपित् इति न्यासः क्रियते। प्रणिदापयति इत्यत्र पित्वाभावात् न घुसंज्ञा प्रतिषेध प्रसक्तिः। दाप् दैपोश्च पित्वात् घुसंज्ञा प्रतिषेधः सिद्ध्यति इति वर्तते। परन्तु अस्मिन् न्यासे सूत्रं तर्हि भिद्यते इति दोषस्तु वर्तते एव।
अवदातं मुखमित्यत्र घुसौज्ञावारणाय दाधाघ्वपित् इति न्यासः कृतः, परन्तु सूत्रं भिद्यते इत्युक्तं किल, अतः भाष्यकारैः इदमुच्यते यथा न्यासमेव अस्तु इति। दाधाघ्वदाप् इति न्यास एव भवतु इति। तर्हि अवदातं मुखमित्यत्र कथं घुसौज्ञा प्रतिषेधः सिद्ध्यति इत्युक्तौ सिद्धमनुबन्धस्य अनेकान्तत्वादित्युक्तं किल। तत्र अनुबन्धानाम् अनेकान्तत्वात् तत्र एवमुच्यते इति। दैप् धातोः पकारस्य इत्संज्ञायां दाब्रूपत्वं नास्ति कथमिति पृष्टं किल। परन्तु अनुबन्धानाम् अनेकान्तत्वात् तत्र पकारसद्भावेपि आत्मप्राप्त्या न दोषः इति। अनन्तरं दाप्रतिषेधे न दैप्यनेजन्तत्वात् सिद्धमनुबन्धस्य अनेकान्तत्वात् इति प्रश्नोत्तरानन्तरं भाष्ये एकान्तत्वपक्षे दोषः वर्तते किल इति पृष्टम्। अनुबन्धाः एकान्ताः इत्यपि पक्षः सिद्धान्तपक्षः अयं शास्त्रे वर्तते। एवञ्च तदानीं किमुक्तम्, अनुबन्धाः अनेकान्ताः इत्यत्र यो ह्यवयवः सः कदाचित् तत्र उपलभ्येत इति। इदानीम् एकान्तत्वपक्षे उच्यते शास्त्रे तत्र उपलम्भात् अन्यत्र अनुपलम्भात् इति। अनवयवो हि काकादिः एकजातीय संबंधेन गृहवृक्षादिषु उपलभ्यते न तथा अयम् इत्यपि तत्र उक्तम्। यदि अनवयवः स्यात् अनुबन्धः तर्हि काकादिवत् तत्र तत्र उपलभ्येत, परन्तु नोपलभ्यते। अतः एकान्ताः अवयवाः अनुबन्धाः इत्येव वक्तव्यम्। एवञ्च यदा दैप् धातोः पकारः अनुबन्धः अवयवः भवति तर्हि एजन्तत्वं नास्ति, अनेजन्तत्वात् आत्मन्न प्राप्नोति, दाब्रूपत्वं नास्ति, कथम् अदापिति प्रतिषेधः सिद्ध्यति अवदातं मुखमित्यत्र इति प्रश्नः वर्तते। तत्र इदं समाधानं पकारलोपोत्तरम् आत्वं भवति इति। दैपि पकारलोपः क्रियतां दै इति भवति, इदानीम् आत्वं क्रियतां दा इति भवति। अयि भोः, पकारलोपानन्तरं दाब्रूपत्वं कथं भवति, दारूपत्वमेव वर्तते किल इत्युक्तौ इदं समाधानं भूतपूर्वगत्या भविष्यति इति। भूतपूर्वगतिः आश्रियते। पूर्वं पकारः अस्ति किल, लोपानन्तरं पकारः अपगतः, परन्तु भूतपूर्वगत्या अत्र दाब्रूपत्वं वर्तते इति कृत्वा अदापिति प्रतिषेधः सिद्ध्यति। एतच्चात्र युक्तं यत् सर्वेष्वेव सानुबन्धकग्रहणेषु भूतपूर्वगतिः विज्ञायते इति। अवदातं मुखमित्यत्र दैप् धातोः निष्ठाप्रत्यये पकारलोपानन्तरं आत्वे भूतपूर्वगत्या दाब्रूपत्वं वर्तते इति कृत्वा अदापिति निषेधः प्रवर्तते इत्युक्तं किल। इदानीम् अन्यः परिहारः उच्यते नानुबन्धकृतम् अनेजन्तत्वम् इति। अनुबन्धकृतम् अनेजन्तत्वं नास्ति, नाम अनुबन्धसद्भावेपि एजन्तत्वं वर्तते एव इति परिभाषायाः अर्थः। कुतः इत्युक्तौ अनुबन्धाः एकान्ताः इति सिद्धान्तपक्षे दैप् धातोः पकारः अवयवः, तस्मिन् सति एजन्तत्वं नास्ति, आत्मं कथं भवति इत्युक्तौ इयं परिभाषा आरब्धा। नानुबन्धकृतम् अनेजन्तत्वमिति तत्र उदीचां माङ्गो व्यतिहारे इति निर्देशः ज्ञापकः, माङ्गः इति निर्देशः ज्ञापकः। मेङ् धातुः माङ् इति कथं भवति, ङकारलोपानन्तरं यदि आत्मं भवति तदा मा भवति, माङ्त्वं कथं भवति। अतः ङकारसद्भावेपि तत्र आत्मं कृतमिति हेतोः अनुबन्ध
एकान्तत्वपक्षे कथम् आत्मं भवति इत्यस्य प्रश्नस्य इदमेव समाधानं नानुबन्धकृतम् अनेजन्तत्वमिति। अतः ङकारसद्भावेपि मेङ्गि आत्वे माङ् इति व्यवहारः सिद्धो भवति। एवमेव अवदातं मुखमित्यत्रापि दैप् धातोः निष्ठाप्रत्यये अनुबन्धकृतस्य अनेजन्तत्वस्य अस्वीकारात् अनुबन्धसद्भावेपि एजन्तत्वस्यैव सद्भावात् पकारे श्रूयमाणेपि एजन्तत्वात् आत्मं भविष्यति, दाब्रूपत्वं भविष्यति। अतः दैपः अदापिति घुसंज्ञा प्रतिषेधः सिद्ध्यति। अवदातं मुखमित्यत्र दा इत्यस्य घुसंज्ञायाः प्राप्तिः नास्ति। अचोपसर्गातः इति सूत्रेण दकारस्य तकारादेशस्यापि प्राप्तिः नास्ति। अवदातं मुखमित्यत्र दा इत्यस्य घुसंज्ञावारणाय इदं परिहारान्तरमुच्यते। अथवा दाप् एवायं न दैप् इति। धातुपाठे दैप् शोधने इति स्थाने दाप् शोधने इत्येव पठ्यते। एवञ्च साक्षात् दाब्रूपत्वात् अदापिति घुसंज्ञा प्रतिषेधः सिद्धो भवति। अवदातं मुखमित्यत्र दकारस्य तकारादेशप्राप्तिः नास्ति। इदानीम् अयं प्रश्नः वर्तते, कथम् अवदायति इति। यदि दैप् धातुः स्यात् तर्हि लटि तिपि शपि एजोयवायावः इति सूत्रेण आयादेशे अवदायति इति रूपं सिद्ध्यति। इदानीं यदि दैप् स्थाने दाप् इति पठ्यते कथम् अवदायति इति रूपं सिद्धं भवति इति। तत्र इदं समाधानं वस्तुतः दैप् शोधने इति धातुः भ्वादिषु पठितः, इदानीं भ्वादिषु न पठ्यते, किन्तु दाप् शोधने इति धातुः दिवादिषु पठ्यते परस्मैपदी। अतः अवपूर्वकात् दाप् शोधने इति दैवादिकात् धातोः लटि तिपि दिवादिभ्यः स्यन् इति सूत्रेण स्यन् प्रत्यये अवदायति इति रूपं सिद्धं भवति। एवञ्च दैप् स्थाने दाप् इति पाठात् साक्षात् दाब्रूपत्वस्य सद्भावात् अवदातं मुखमित्यत्र दा इत्यस्य घुसंज्ञा प्रतिषेधः सिद्धो भवति। अचोपसर्गात्तः इति तादेशप्राप्तिः नास्ति इति सर्वं समञ्जसम् इति भवद्भिः अवश्यं भावनीयम्।